मीझमणिहं रुद्राणुवाकाञ्जवन्ध्यायन्नीप्सिद्धये श्रीभ्रमराम्बा समेत मल्लिकार्जुनस्वादेवता परब्रह्मणे नमो नमः। प्रार्थितः पूर्वकनमस्कारान् समर्पयामि। सद्योजातं प्रपद्यामि इत्यावाहनं समर्पयामि। सद्योजाताय वै नमो नमः। आसनं समर्पयामि। भवे भवेनाति पादयोः पाद्यं समर्पयामि। अतिभवे भवस्ववाम् उपचारकमङ्गलस्त्राणम्। ॐ आपोहिष्ठामयो भवस्तानपूज्येन धातना महेरणाय चक्षते यो वश्यवदमोहस्तस्य भार्यते हनः सुसतीर्वमातरः तस्मामै नमावो यस्य क्षजान्मधा आपो जनयधा जनः इति शुद्धोदकस्नानं समर्पयामि। नमस्ते रुद्रमणियव उदोदयवे नमः। नमस्ते बृहन्मने बाहुप्रिया मुदवे नमः। या दैहस्य पदमाजिमं नभो